कर्पूर ही आरती होईल। आरती नंतर दर्शनास प्रारंभ होईल। अब शिरडी माझे पंढरपुर यह आरती होगी। आरती के बाद दर्शन कतार शुरू होगी। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। हरिः ॐ। इदं विष्णुर्बीजकरमेतरेधानि दधे पदं समूढमस्य पाग्गुसुरे स्वाहा। सशङ्गजकरं सकरीटकुण्डलं सपीतवसरं सरसेरुहेक्षणं सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। प्रातः पूजनार्थे सर्वोपचारार्थे गन्धाक्षदपुष्पैः सम्पूज्य अथ धूपः। वनस्पतिरसोद्भूतो गन्धाढ्यो गन्ध उत्तमः अग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपमाघ्रापयामि। दीपं साज्जञ्जवर्ति संयुक्तं वह्निना योजितं मया। दीपं गृहाण देवेश त्रैलोक्यतिमिरापः। दीपं दर्शयामि। आसादितनैवेद्यं निवेदयामि। चतुष्कोणमण्डलं कृत्वा तदुपरि नैवेद्यपात्रं निधाय गायत्रीमन्त्रेण पात्रान् सम्प्रोक्षयेतु। धेनवाः अमृतीकृत्य सत्यान्तवर्तेन परिखिञ्चामि। नैवेद्यं निवेदयामि। प्राणायो स्वाहा। ॐ अपानायो स्वाहा। ॐ व्यानायो स्वाहा। ॐ उदानायो स्वाहा। ॐ समानायो स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पानीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणायो स्वाहा। ॐ अपानायो स्वाहा। ॐ व्यानायो स्वाहा। ॐ उदानायो स्वाहा। ॐ समानायो स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। करोदवर्तनार्थे चन्दनं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। प्रार्थनापूर्वकं नमस्करोमि। तथा च मङ्गल आरार्तिक्यं दर्शयामि। शिर्डी माझे पंढरपूर साई बाबा रमावर बाबा रमावर साई बाबा रमावर। शुद्ध भक्ती चंद्रभागा भाव पुंडलिक जागा पुंडलिक जागा भाव पुंडलिक जागा। याभो अवघे जन करू बाबांचे वंदन साईंचे वंदन करू बाबांचे वंदन। गणू म्हणे बाबा साई धाव पाव माझे आई पाव माझे आई धाव पाव माझे आई। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। ओम साईराम। सर्व साई भक्तांना कळविण्यात येते की श्रींचे दर्शनानंतर उदीप्रसाद काउंटरजवळ नाश्ता पाकिट व श्रींचे महाप्रसाद भोजनाकरता टोकन कुपन देण्यात येणार आहे। तरी सर्व साई भक्तांनी सदर टोकन वा कुपन घेऊनच नाश्ता पाकिट घेण्यासाठी व श्रींचे महा।